भगवान कृष्ण का यह स्वभाव और सहज रीति है कि समर्पित भक्तों से अतिशय प्रेम करते हैं। प्रभु प्राप्ति के शास्त्रों में अलग अलग उपाय और पद्धतियां बताई गई हैं, लेकिन कृष्ण की कृपा तो मात्र प्रेम के माध्यम से ही प्राप्त हो जाती है। आपकी सुविधा के लिए हमने यहाँ प्रभु श्री कृष्ण की आराधना के लिए विभिन्न आराधना स्तोत्र दिए हैं। इनमें से आपको जो भी उचित लगे उसका पूर्ण श्रद्धा के साथ नियमित जाप करें। इससे मनमोहन श्री कृष्ण निश्चित ही आप पर प्रसन्न होकर इच्छित फल प्रदान करेंगे। कृष्ण सहस्रनाम स्तोत्र। कृष्ण सहस्रनाम स्तोत्र में 16 कलाओं से पूर्ण भगवान श्री कृष्ण के 1000 नाम श्लोकबद्ध रूप से वर्णित है। इनके 1000 नामों से संबंधित इस स्तोत्र का पाठ करने से मनुष्य को किन किन फलों की प्राप्ति होती है, इसका अद्भुत वर्णन इस सहस्रनाम स्तोत्र में प्राप्त होता है। इस पृथ्वी पर 16 कलाओं से संपन्न होने वाले केवल एकमात्र श्री कृष्ण ही थे, जो भगवान विष्णु के अंश से वैवस्वत मन्वंतर के 28वें द्वापर में देवकी के गर्भ में उत्पन्न हुए। इस सहस्त्रनाम स्तोत्र का पाठ करने वाले व्यक्ति समस्त प्रकार के प्रायश्चितों से मुक्त रहते हैं। उनकी ख्याति सर्वत्र व्याप्त रहती है तथा वे त्रिऋण से भी मुक्त रहते हैं। जो पुण्य शिवलिंग की हजारों प्रतिष्ठा करने से प्राप्त होता है, वही पुण्य केवल श्री कृष्ण सहस्रनाम स्तोत्र का पाठ करने से साधक को प्राप्त होता है। अपने जीवन के अंत में वह साधक कृष्ण के यायुज्य को प्राप्त करता है। वंशरक्षामणिस्थिरः राजा हरिहरः क्षोणीं रक्षत्यम्बुधिमेखलां स राजा सर्वतन्त्रज्ञ समभ्यर्च्य वरप्रदं देवं श्रियःपतिं स्तुत्या समस्तौद्वेदवेदितं तस्य हृष्टाशयः स्तुत्या विष्णुर्गोपाङ्गनामृतः स पिञ्च श्यामलं रूपं पिञ्चोत्तसमदर्शयत् स पुनः स्वात्मविन्यस्तचित्तं हरिहरं नृपम् अभिषिच्य कृपावर्षैरमाशत्कृताञ्जलिं। श्रीभगवानुवाच मामवेहि महाभाग कृष्णं कृत्यविदां वर पुरस्थितोऽस्मि त्वद्भक्तया पूर्णाः सन्तु मनोरथाः। संरक्षणाय शिष्टानां तुष्टानां शिक्षणाय च समृद्धे वेदधर्माणां ममांशत्वमिहोदितः। राजन्नाम सहस्रेण रामो नाम्नां स्तुतस्त्वया सोऽहं सर्वविदो तस्मात् प्रसन्नोऽस्मि विशेषतः। मामपि त्वं महाभाग मदीय चरितात्मना। नाम्नां सर्वार्थदायिनां पराशरेण मुनिना व्यासे नाम्नाय दर्शिना स्वात्मभाजा शुकेनापि सूक्तेऽप्येतद्विभावितं तं हि त्वमानुसन्धेहि सहस्रशिरसं प्रभुं। तत्तास्येषु मया न्यस्तं सहस्रं रक्षयिष्यति इदं विश्वहितार्थाय रसनारं गोचरं प्रकाशय त्वं मेदिन्या परभागमसम्मतम् इदं शठाय मूर्खाय नास्तिकाय विकीनिने असूयिने हितायापि न प्रकाशं कदाचन विवेकिने विशुद्धाय वेदमार्गानुसारिणे। आस्तिकायात्मनिष्ठाय स्वात्मन्यनुसृतोदयम्। कृष्णनाम सहस्रं वै कृतधीरे तदीरये। ॐ अस्य श्रीकृष्ण सहस्रनाम स्तोत्र मन्त्रस्य पराशर ऋषि अनुष्टुप् छन्द श्रीकृष्णः परमात्मा देवता श्रीकृष्णेति बीजं श्रीवल्लभेति शक्ति शार्गीति कीलकं श्रीकृष्ण प्रीत्यर्थे जपे विनियोगः। पराशराय ऋषये नमः इति शिरसि अनुष्टुप् छन्दसे नमः इति मुखे गोपाल कृष्ण देवताय नमः इति हृदये श्रीकृष्णाय बीजाय नमः इति गुह्यो श्रीवल्लभाय शक्तये नमः इति पादयो शार्गधराय कीलकाय नमः इति सर्वाङ्गे। श्रीकृष्ण इत्यारभ्य शूरवंशैकृतिरित्यन्तानि अङ्गुष्ठाभ्यां नमः। शौरिरित्यारभ्य स्वभासोद्भासितव्रज इत्यन्तानि तज्जनिभ्यां नमः। कृतात्मविद्या विन्यास इत्यारभ्य प्रस्थान शक्कतारूपेति मध्यमाभ्यां नमः। वृन्दावन कृतालय इत्यारभ्य मथुरा जनवीक्षित श्रीकृष्ण इत्यारभ्य शूरवंशैकधीरित्यन्तानि अङ्गुष्ठाभ्यां नमः। शौरिरित्यारभ्य स्वभासोद्भासितव्रज इत्यन्तानि तज्जनिभ्यां नमः। कृतात्मविद्या विन्यास इत्यारभ्य प्रस्थानशकाकारूढ इति मध्यमाभ्यां नमः। वृन्दावनकृतालय इत्यारभ्य मथुरा जनवीक्षितेत्यानामिकाभ्यां नमः। रजकप्रतिघातक इत्यारभ्य द्वारकापुरकल्पन इति कनिष्ठिकाभ्यां नमः। द्वारकानिलय इत्यारभ्य पराशर इति करतलकरपृष्ठाभ्यां नमः। एवं हृदयादिन्यासः। ज्ञानं चित्प्रेम पुंसां विगलित मनसां बाललीला विलासं केशां गोपाल लीलाङ्कितरसिकतनुर्वेणुवादेन देवम्। केशां वामा समाजे जनित मनसि जो दैत्यदर्पापहैवम् ज्ञात्वा भिन्नाभिलाषं स जयति जगतामीश्वरस्तादृशो भूत्। क्षीराब्दौ कृतसंस्तवः सुरगणैः ब्रह्मदिभिः पण्डितैः प्रोद्भूतो वसुदेव सद्मनि मुदा चिक्रीड्य गोकुले। कंसद्वंशकृते जगाम मधुरां सारामसद्वारकां गोपालोऽखिल गोपिका जनसखा पायादपायात् सन्नः पायादपायात् सन्नः। कल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतौ सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनरतं दिव्याङ्गभूषं भजे। केषाञ्चित् प्रेम पुंसां विगलित मनसां बाललीला विलासं केषां गोपाललीलाङ्कितरसिकतनुर्वेणुवादेन देवं केषां वामा समाजे जनित मनसि जो दैत्यदर्पापहैवं ज्ञात्वा भिन्नाभिलाषं स जयति। जगतामीश्वरस्तादृशोऽभूत्। क्षीराब्दौ कृतसौष्ठवः सुरगणैः ब्रह्मदिभिः पण्डितैः प्रोद्भूतो वसुदेव सद्मनि मुदा चिक्रीड्य गोकुले। कंसध्वंसकृते जगाम मधुरां सारामसद्वारकां गोपालोऽखिल गोपिका जनसखा पायादपायात् स नः। कलेन्दीवरकान्तिमिन्दुवदनं।